कीदृशं समर्पणं गुरौ मुनिजिन चन्द्रविजयः कश्चन वृद्धः गुरुः स्वशिष्यवृन्देन सह आश्रमे वसति स्म। गुरुः तत्र शिष्येभ्यः सर्वासां कलानां शिक्षां प्रयच्छति स्म। सर्वे अपि शिष्याः विभिन्नासु कलासु प्रावीण्यप्राप्त्यर्थं प्रयत्नवन्तः आसन्। गुरुः अपि तान् सर्वान् दृष्ट्वा हृदि अतीवानन्दम् अनुभवन् आसीत्। विविधरीत्या सदा शिष्यान् शिक्षयितुम् उद्यमशीलः गुरुः एकदा विचारेषु निमग्नः आसीत्। सः चिन्तयति स्म, मम पार्श्वे बहवः शिष्याः सन्ति, तेषु मदुत्तराधिकारी कः भविष्यति। एतेन विचारेण गुरोः मनः व्याकुलताम् अनुभवति स्म। एकदा सहस्रकिरणोदये जाते गुरुः सर्वान् शिष्यान् आहूतवान्। ततः सः उत्तराधिकारी पदचिन्तां शिष्याणां पुरतः उपस्थाप्य अवदत्, अहं भवतां सर्वेषाम् एकां परीक्षां करिष्यामि। तस्यां परीक्षायां यः उत्तीर्णः भविष्यति तस्मै मदुत्तराधिकारिपदम् अर्पयिष्यामि इति। सर्वे शिष्याः परस्परम् अस्य विषयस्य चर्चाम् अकुर्वन् अस्मिन् पदे स्थातुं योग्यः कः इति चिन्तयन्ति स्म ते। एकदा गुरुः गृहस्य ऊर्ध्वतलं प्रति सर्वान् शिष्यान् आकारितवान्। शिष्याः झटिति गुरोः समीपे उपविष्टाः। शान्तस्वरेण गुरुः अब्रवीत्, पूर्वं मया उत्तराधिकारिविषयः उपस्थापितः आसीत् एव। यः शिष्यः इतः अधः कूर्दनं करिष्यति सः मम उत्तराधिकारिपदं प्राप्स्यति। ततः गुरुः ज्येष्ठं शिष्यम् आह्वयत्। सः ज्येष्ठः शिष्यः शिरः किञ्चित् धूनयन् तत्कार्यकरणाय निषेधं सूचयन् अचिन्तयत्, गुरोः वयसा सह मतिः अपि कुण्ठिता इति। द्वितीयं शिष्यं यदा सः आह्वयत् तदा सः द्वितीयः शिष्यः वदत्, अहं यदि पञ्चत्वं प्राप्नुयां तर्हि उत्तरपदं मृताय शरीराय दीयेत किम्? ततः तृतीयं शिष्यम् आहूय गुरुः तत्कार्यं यदा अकथयत् तदा तृतीयः शिष्यः अचिन्तयत्, अस्माकं मारणात् किं प्राप्येत? शिष्यं प्रति गुरोः एतादृशी दुष्टबुद्धिः न स्यात्। ओहो, कालस्य कुटिला गतिः। एषः क्रमः निरन्तरम् अनुवृत्तः। तदा गुरोः मनसि चिन्ता अजायत, मया किं कोऽपि समर्थः उत्तराधिकारी न प्राप्येत इति। आश्चर्यं नाम तावता कश्चन लघुशिष्यः त्वरितं तत्र आगत्य गुरोः चरणयुगलं नत्वा तस्य आज्ञां प्राप्य अविचार्य एव अधः अपतत्। तावता अधः अनेक वादित्रघोषाः कर्णयुगले अपतन्। तदा अनेकैः भक्तैः परिवृतः लघुशिष्यः मुदितः सन् गुरोः समीपम् आगतः। तदा गुरुणा सर्वेभ्यः शिष्येभ्यः सुमधुरभाषया उपदेशः दत्तः। उत्तराधिकारिपदस्य भोक्ता स एव भवति यस्मिन् शिष्ये संज्ञानं श्रद्धा समर्पणं चेति त्रयः गुणाः भवन्ति। केचित् शिष्याः अत्र सन्ति ये च पठन् पाठनमात्रं जानन्ति किन्तु गुणवृद्ध्याः वार्ताम् अपि न स्पृशन्ति। केषाञ्चित् शिष्याणां ज्ञानम् अस्ति किन्तु अन्यौ द्वौ गुणौ न भवतः। केषुचित् शिष्येषु श्रद्धा अस्ति परन्तु समर्पणं नास्ति। लघुशिष्ये इव त्रयोऽपि गुणाः एकस्मिन् विरलतया एव प्राप्यन्ते।